अस्तु अन्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति जनैर्पुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अ, तत्र आम्, 31 पाठः गतपाठः प्रवृत्तः। यस्मिन् 31 पाठे तत्र पूर्वे कर्तरि इति सूत्रादारभ्य वयं विचारं कृतवन्तः। पूर्वपदं कर्तृवाचकं यदा भवति तदा तत्र धातोः टप्रत्ययः भवति। कर्तृवाचिनि पूर्वपदे उपपदे सर्तेष्टः स्यात् इति अर्थः दृष्टः। पूर्वः सरति इति पूर्वसरः इति तत्र उदाहरणं दृष्टं। किञ्च कर्तरि किम् इति प्रत्युदाहरणं यदा पृष्टं तदा पूर्वं देशं सरति इति पूर्वसारः इति च तत्र लक्षितम्। नाम प्रत्युदाहरणे अपि विचारः कृतः। ततः क्रियो हेतुताच्छील्यानुलोम्येषु इति सूत्रम् अस्माभिः पठितं। तत्र हेत्वर्थे गम्यमाने ताच्छील्यार्थे गम्यमाने आनुलोम्यार्थे च गम्यमाने कृधातोः टप्रत्ययः भवति इति सूत्रस्य अर्थः अस्माभिः तत्र दृष्टः। आम्, ततः अत्र यशस्करी विद्या इति यदुदाहरणं साधितं तत्र अतः कृगमिकंसकुम्भ इत्यादि सूत्रद्वारा अतः कृकमिकंसकुम्भ पात्रकुशाकर्णी श्वनव्ययस्य इति यत् सूत्रं भवति तेन सूत्रेण विसर्गस्य सत्वम् अर्थात् सकारादेशः भवति इति अस्माभिः तत्र पठितम्। एवमेव ताच्छील्यार्थे श्राद्धकरः इति उदाहरणम् आनुलोम्यार्थे वचनकरः इति चोदाहरणम् अस्माभिः तत्र साधितम्। मन्यः एतावान् विषयः गते पाठे पठितः। मन्ये एषः विषयः भवतां स्पष्टः स्यात्। पठितांशम् आदाय कश्चन प्रश्नः कापि शङ्का काचित् जिज्ञासा यदि भवताम् अस्ति तर्हि भवन्तः प्रष्टुमर्हन्ति। अन्यथा वयम् अधुना अग्रिमं सूत्रम् आदाय अग्रिमस्य पाठस्य आरम्भं कुर्मः। इदानीं तावत् अस्माकं क्रमे आम्, तत्र 32 पाठः अस्य पूर्वकृदन्तप्रकरणस्य आरब्धः भवति। तत्र टप्रत्ययप्रकरणे अथवा टप्रत्ययस्य प्रसङ्गे वयं स्मः। टप्रत्ययविधायकं सूत्रान्तरं किञ्चन पठ्यमानं वर्तते। सूत्रं पश्यन्तु। दिवा विभा निशा प्रभा भास्कारान्तानन्तादिबहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चे चित्र क्षेत्र संख्या जङ्घा बाह्वहर्य तद्धनुप्ररुष्टु इति दीर्घं सूत्रं वर्तते। अस्य सूत्रस्य तत्र पदच्छेदं वयं करिष्यामः। यद्यपि तत्र अ, अष्टाध्याय्याः पारायणं कृतवतां तु सूत्रस्य उच्चारणे कष्टं न भवति, परन्तु तत्र प्रथमतया यदा पश्यामः ओह् एतादृशमपि किमपि सूत्रमस्ति वा इति।
तदा किञ्चित् विस्मयः जायते। इतोपि दीर्घाणि दीर्घाणि सूत्राणि अष्टाध्याय्यां सन्ति। उञ्छणकठजल इत्यादीनि, अथवा अचतुर विचतुर सुचतुर इत्यादीनि च इतोपि सुदीर्घाणि सूत्राणि वर्तन्ते। अस्तु, चिन्ता नास्ति, तानि यदा यदा आगमिष्यन्ति तदा तदा द्रक्ष्यामः। पद परिचयम् अस्य सूत्रस्य वयं प्राप्नुमः। अस्मिन् सूत्रे एकमेव पदमस्ति, समस्तपदम् अस्ति। न गते पुटे इतः दृष्टं खलु, दिवा विभानिशा प्रभभास्कारान्तानन्तादि बहुनान्दी किन लिपि लिबि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जंघा वापहर्य तद्धनुरुषु इति सप्तमी विभक्तेः बहुवचनं। यथा रामेषु तद्वत् एतद् अपि समस्तपदम् अस्ति। समीचीनम्। अस्य एकवारं वयं पदच्छेदं क्षन्तव्यं विग्रहं पश्यामः। समासविग्रहं समस्तपदस्य अस्य विग्रहं वयम् अधुना कुर्मः। आम्, तत्र पश्यन्तु, अत्र पश्यन्तु। दिवा च विभा च प्रभा च, दिवा च विभा च निशा च प्रभा च भाश्च, हम्म, कारश्च भास्कारान्त भास्कार एकक्षणं भास्कारान्तानन्त, अत्र किञ्चित् लेखने दोषः अस्ति, परिष्कुर्मः। दिवा विभा निशा प्रभा भास्करा नास्ति, भास्कारा। अत्र एवम् आकारम् अपि भवन्तः अवगच्छन्तु, भास्कारा। अतः तत्र कथं विग्रहः वक्तव्यः, भाश्च एतावत्पर्यन्तं विग्रहः उक्तः खलु। कारश्च, समीचीनं। कर इति जातमस्ति, सः दोषः अस्ति, प्रिण्टिङ्ग् मिस्टेक्। कारश्च, अन्तश्च, कार प्लस् अन्त कारान्त, अन्तश्च। तदनन्तरम् अनन्तश्च, आम्, अनन्तश्च, अनन्तादि, अनन्त प्लस् आदि अनन्तादि, आदिश्च, आदिश्च। सम्यक्, एतावत्पर्यन्तं कृतं खलु। आदि, ततः बहुश्च, ततः नान्दी च, ततः नान्दी अनन्तरं किं शब्दः अपि अस्ति अत्र, किञ्च, लिपिश्च, लिबि शब्दः भवति, लिबिश्च, बलिश्च, भक्तिश्च, कर्ता च, कर्ता इत्यत्र मूलशब्दः कः, कर्ता इत्यत्र मूलशब्दः कः, कर्तृ। स एव अत्र पठितः अस्ति, कर्ता च, चित्रं च, क्षेत्रं च, संख्या च, जङ्घा च, बाहुश्च, बाहु बाहु, अहश्च, बाहु अहश्च, यच्च, यत् यत् यच्च, पुनः यत् अनन्तरम् अत्र तत् अपि अस्ति, तच्च, पुनः धनुः, धनुष् इति शब्दः, तत्र षकारस्य श्रवणं न भवति, विसर्गस्य एव श्रवणं भवति। धनुः च, तदनन्तरम् अरुश्च, धनुः प्लस् अरु, अरुष्, धनुररुष्, एते अत्र शब्दाः वर्तन्ते। समीचीनम्। तर्हि पश्यन्तु, एकवारं गणनं कुर्मः, कति सन्ति। सूत्रं पश्यामः। दिवा विभा निशा प्रभा भास्कार अन्त अनन्त आदि बहु नान्दी किं लिपि लिबि बलि भक्ति कर्तृ चेत चित्र क्षेत्र संख्या जंघा बाहु अहन यत् तत् धनुष अरुष, स्थायि 27 सन्ति इति मम गणनायाम् आगताः। सम्यक्, मया षड्विंशतिः अङ्कः। षड्विंशतिः पश्यामि सन्ति। पश्यामि महोदय। अस्तु, चिन्ता नास्ति, एकम् इतस्ततः क्लेशः नास्ति, परन्तु नाम गणनायां दोषवशात् एकम् इतस्ततः भवितुमर्हति मम पक्षात्। न, 27 एव। 27 अस्तु, चिन्ता नास्ति। हा,
तर्हि अत्र एतेषाम् इतरेतरयोगद्वन्द्वः अस्ति। हम्म? तदेव दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दिकीन् लिपि लिपि बलि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाफ हरितद्धनुररुषः तेषु दिवा विभा निशा प्रभा भास्कारान्तानन्तादि बहुनान्दिकीन् लिपि लिपि बलि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाफ हरितद्धनुरुषु यथा इतरेतरयोगद्वन्द्वे विग्रहं वदामः तद्वत् तत्रापि विग्रहः उक्तः। किं टेलिग्राम् मध्ये कः सन्देशः अस्ति? नमस्कारः महोदय, अन्तर्जाले किञ्चित् क्लेशम् अस्ति, अहं कक्षाम् आगन्तुं न शक्नोमि। अस्तु, चिन्ता पश्चात् वीडियो रिकार्ड् तु वयं दद्मः एव, नास्ति चिन्ता। भवतु, इदानीं तत्र आम् इतरेतरयोगद्वन्द्वः दृष्टः खलु? एकक्षणं कवापि प्रविशति। सुधा महोदय, अस्तु। हा, इतरेतरयोगद्वन्द्वः अत्र अस्ति एव खलु? तर्हि इदानीं किं किम् अनुवर्तते तद् सूत्रस्य अर्थः करणीयः खलु, तद् द्रष्टव्यम्। अत्र क्रियोहेतुताच्छील्यानुलोमेषु इति यत् पूर्वं प्राक्तनं सूत्रं गते पाठे पठितं खलु, तत् सर्वमपि अनुवर्तते। चरेष्टः इत्यतः टः अनुवर्तते, कर्मण्यण इत्यतः कर्मणि इत्यनुवर्तते, सुपिस्थ इत्यतः सुपि इत्यनुवर्तते, धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र तत्र सम्बद्धाः सन्ति। तर्हि सूत्रार्थम् अत्र पश्यन्तु। एषु क्रियष्टः स्यात् हेत्वादिषु, नाम एते ये सूत्रे दिवाविभादयः सप्तविंशतिः पठिताः सन्ति, एते उपपदरूपेण यदा भवन्ति तदा एतेषु उपपदेषु सत्सु हेत्वादिषु अर्थेषु गम्यमानेषु त्रयः हेत्वादयः अर्थाः गते पाठे पठिताः खलु। हेतुः ताच्छील्यम् आनुलोम्यं च। तेषु अर्थेषु गम्यमानेषु अत्र कृ धातोः टप् प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः भवति। समीचीनं। तर्हि इदानीं पश्यन्तु, उदाहरणानि पश्यामः। दिवाकरः, भवद्भिः एषः शब्दः तु अति प्रसिद्धः श्रुतपूर्वः स्यादेव। अथ दिवा करोति एवं विग्रहः भविष्यति। दिवा इति किञ्चन अव्ययम् अस्ति, आकारान्तम् अव्ययम्। स्त्रीलिङ्गम् अस्ति इति न शङ्कनीयम्, आकारान्तम् अव्ययम् अस्ति। अतः कस्मिन् अर्थे? दिनार्थे अथवा दिवसार्थे। तर्हि तादृशं दिनं कः करोति? सूर्यः करोति। अतः सूर्यस्य पर्यायवाचकः एषः शब्दः भवति दिवाकरः। तर्हि दिवा इति उपपदे कृधातोः दिवा विभानिशा प्रभा भास्कारान्तानन्तादि बहुनान्दिकिन् लीपि लीबि बलि भक्ति कर्तृचित्र क्षेत्र संख्या जङ्घा बाह्वः तद्धनुरुषु अनेन सूत्रेण टप् प्रत्ययः भवति। दिवा कृ ट ट एतस्य अवशिष्यते। धातोः सार्वधातुकारधातुकयोः इत्यनेन गुणः भवति, सचरपरः सन् भवति। अतः दिवाकर दिवाकर इति तत्र रूपं सिद्धं भवति। ततः ऋत्वविसर्गादिकं कृत्वा दिवाकरः इति रूपं सिद्धं जायते। आम्, दिवाकरः दिवाकरौ दिवाकराः रामशब्दस्य यथा रूपाणि भवन्ति तथा रूपाणि अत्रापि भवन्ति। अग्रे अग्रिमं रूपं पश्यामः। विभां करोति इति विभाकरः। समीचीनम्। कस्य पर्यायशब्दः अस्ति? चन्द्रस्य। खलु? विभा तत्र
प्रभाविशेषः भवति, प्रकाशविशेषः भवति। अतः तत्र विभां करोति, परन्तु विभा इति यः शब्दः अस्ति सः शब्दः दिवा इति शब्दवत् अव्ययं तु नास्ति, तदपि अत्र स्मर्तव्यम् इति अस्ति। सूर्यस्यैव नामान्तरम् अस्ति, चन्द्रस्य न, सूर्यस्यैव अस्ति। अग्निः इत्यपि अस्ति, सूर्यः इत्यपि अर्थः अस्ति। चित्रकवृक्षः, अर्कवृक्षः। चन्द्रः नास्ति, क्षन्तव्यः, चन्द्रः इति मया भ्रमवशात् उक्तं। सूर्यः इत्येव अर्थः अस्ति विभाकरः इत्यस्य। तर्हि विभां करोति इति विग्रहे रूपसिद्धिः तु पूर्वदेव अस्ति। आम्, अत्र विभा अम् कृ इति भवति, सुपोधातु प्रातिपदिकतेन अम् एतस्य लोपं कर्तुं न विस्मरन्तु, अन्यत् तु सर्वं प्रचलति सम्यक्। तर्हि दिवाकरः इति साधितं, विभाकरः इति च उदाहरणं साधितं। अम् इति लोपः न भवति वा? कस्य आं भवति खलु, सुपोधातु प्रातिपदिकयोः इत्यनेन। दिवाकरः इत्यस्मिन् अपि भवति किल, तत् दिवा तु अव्ययम् दिवा अस्ति, वस्तुतः अव्ययम् अस्ति, तत्र तु सुप्रत्ययः भवति, तत्रापि लोपः भवति किल? सुप्रत्ययः भवति चेदपि तत्र तद् भवितुम् अर्हति, परन्तु ततः पूर्वम् अव्ययम् अस्ति इति कारणात् अव्ययादाप्सुकः अव्ययादाप्सुपः इति नेन इत्यपि काचित् व्यवस्था तत्र अस्ति। अस्तु, अस्तु। तथा अस्ति मान्यः। अत्र तु सुपोधातु प्रातिपदिकयोः इत्यनेन लोपः भवति। कुत्र? विभा विभा अम् कृ इत्यस्मिन् अम् इत्यस्य लोपः केन सुपोधातु प्रातिपदिकयोः वा? सत्यं सत्यं, सुपोधातु अस्तु, प्रातिपदिक इत्यनेन। अस्तु। दिवा विभा, दिवा विभा निशा, अग्रिमशब्दः कः? निशा। निशा तु, निशाकरः तु चन्द्रमा एव भवति। तर्हि निशा इति उपपदे सति निशां करोति इति निशाकरः। यद्यपि तदेव, कुतः नाम तस्य प्रसिद्धिः रात्रौ एव अस्ति। कस्य? चन्द्रस्य। रात्र्या सह तस्य सम्बन्धः, दिवसेन सह तु सम्बन्धः दिवसेपि कदाचित् दृश्यते यद्यपि चन्द्रः, परन्तु दिवसः चन्द्रकारणात् जायते इति वस्तुतः नास्ति खलु। यद्यपि रात्रौ अपि चन्द्रस्य प्रकाशः यदि अस्ति तत्रापि सूर्यः एव कारणीभूतः भवति, परन्तु सामान्यतया नाम लक्षणा एषा, नाम चन्द्रः निशां करोति। अन्यथा कृष्णपक्षे अमायां तिथौ अथवा कृष्णपक्षस्य तिथिषु यदा चन्द्रः न भवति तदा किं रात्रिर्न भवति वा? भवत्येव खलु। तथापि निशया सह चन्द्रस्य सम्बन्धः प्रसिद्धः इति कारणात् तथा लक्षणया तथा उच्यते यत् चन्द्रः निशां करोति, अतः एषः निशाकरः अस्ति। सम्यक्। प्रत्ययः, अम्लोपः, गुणादिकं तत्सर्वं पूर्वदेव अस्ति। दिवा विभा निशा प्रभा, तदपि अस्ति खलु, दिवा निशा प्रभा। तस्य मूले उदाहरणं न दत्तं, परन्तु तदस्माभिः स्वयं साधनीयम्। दिवा निशा प्रभा, प्रभां करोति इति प्रभाकरः। सूर्यस्य एव नामान्तरं भवति खलु प्रभाकरः इति। अथवा चन्द्रं वदन्ति वा? एकवारं कोशं पश्यामि। न, सूर्यस्य एव, न न, चन्द्रः अपि अस्ति। अ, अग्निः, चन्द्रः, सूर्यः इति समुद्रः। यदि भवन्तः कल्पद्रुमादिकं पश्यन्ति तत्र अर्कवृक्षः इत्यादयः तत्र अर्थाः प्रभाकर इति शब्दस्यापि भवन्ति। अस्तु। दिवानिशा प्रभा, भास अस्ति खलु अग्रिमः शब्दः। भवन्तः मूलसूत्रमपि पश्यन्तः भवन्तु। गते पुटे मूलसूत्रस्य आरम्भः जातः अस्ति मम PDF मध्ये, भवतां क्वचित् यदि अस्ति तर्हि पश्यन्तु अथवा शृण्वन्तु। भासं करोति इति विग्रहः भविष्यति। तर्हि भाः नाम का? दीप्तिः, कान्तिः, अथवा प्रकाशविशेषः।
भासं करोति इति विग्रहे भास अम् कृ इति स्थिते तदेव विभक्तिलोपे भास कृ ट धातोः गुणः उरण्डपरः इत्यादिकं कृत्वा भास्कर अभास्कर भास्कर इति स्थिते ससजुषोरुः इत्यनेन भास इत्यस्य सकारस्य रुत्वं भवति भारुकरः ततः रु एतस्य रेफस्य विसर्गः भाहकर समीचीनं ततः अत्र विसर्गस्य स्थाने किं भवति नाम आदौ विसर्जनीयस्य सः इत्यनेन सकारादेशः प्राप्तः भवति परन्तु विसर्जनीयस्य सः एतस्य अपवादः अस्ति कः कुप्वोः कः पौचः तेन अत्र जिफमूलीयः अपि प्राप्यमाणः अस्ति जिफमूलीयः यदि स्यात् तर्हि तु एवं रूपं स्यात् भाः पश्यन्तु जिफमूलीयमेव लिखन्ति खलु एवम् एवं च दृष्टं स्यात् कदाचित् तर्हि एवं रीत्या भाः करः इति अनिष्टं रूपं स्यात् अतः जिफमूलीयम् अपि एतत् प्रबाध्य तत्र सूत्रमुच्यते कस्कादित्वात् समासः नाम एतत् सूत्रं पूर्वं पठितमस्ति सन्धिप्रकरणे पठ्यते कस्कादिषु च तेन सूत्रेण क्षन्तव्य समासः इति न कस्कादित्वात् सः नाम कस्कादिगणे अस्य शब्दस्य भास्करशब्दस्य अन्तर्भावकारणात् अत्र विसर्गस्य नित्यं सकारादेशः एव भवति जिह्वामूल्यविधानं तु न भवति इति भावः तथा विभक्तिकार्ये कृते भास्करः इति उदाहरणमपि सिद्धं भवति सम्यक् अग्रिमः शब्दः कः अस्ति सूत्रे कार कस्कादि आम् कस्कादिषु च इति तु तत्र हल्सन्धिप्रकरणे आगच्छति न आम् आम् तेन आम् किम् किल आम् अस्तु अस्तु आम् तत्र आगच्छति समासप्रकरणे तु तम् अतः तथा आम् आम् सकारः भवति किल तत्र जिह्वामूलेः न भवति सकारः एव भवति आम् आम् जिह्वामूल्यं न भवति सकारादेशः एव भवति समीचीनम् एवञ्च सर्वाणि उदाहरणानि ग्रन्थकारः न दत्त ग्रन्थकारेण न दत्तानि सन्ति परन्तु अस्माभिः तु क्रमशः निश्चयेन द्रष्टव्यानि यथा अत्र पश्यतु अग्रिमशब्दः कः अस्ति भास्कार मया उक्तमासीत् खलु अत्र कर नास्ति कार अत्र कार इति शब्दः अस्ति तर्हि कारं करोति इति कारकरः एवं खलु कारशब्दः कार्यार्थे प्रयुज्यते कार अकारान्तः शब्दः कोऽर्थः कार्यम् इत्यर्थः निश्चयः इत्यपि अर्थः अस्ति वधः इत्यपि अर्थः अस्ति बलिः यत्नः पतिः क्रिया विशेषः तुषारशैलः एतादृशाः बहवः अर्थाः अस्माभिः कारशब्दस्य प्राप्तुं शक्यन्ते कोशे समीचीनं तर्हि यं कमपि अर्थं स्वीकृत्य वयमत्र कारं करोति इति कारकरः इति उदाहरणं साधयितुं शक्नुमः एव समीचीनम् इति अस्ति आम् अग्रिमं शब्दं पश्यामः कः शब्दः अन्त अन्तः अन्त अन्तशब्दः अन्तं करोति कार अनन्तरम् अत्र पश्यतु कार प्लस् अन्त कारान्त अन्तं करोति अन्तशब्दः अन्तिमार्थे प्रसिद्धः वर्तते तत् करोति अन्तकरः अग्रे शब्दः अस्ति अनन्त कश्चन अन्तं न करोति अनन्तं करोति
यथा अनन्तं कः करोति, स तु ईश्वरः एव भवितुमर्हति। अतः यः अनन्तं करोति स अनन्तकरः। तदनन्तरम् अग्रे शब्दः कः अस्ति, आदिशब्दः। एकक्षणम् अत्र भट्टोजीदीक्षितः तु साक्षात् बहुशब्दं प्रति गतवान्। नाम मध्यस्थानि उदाहरणानि स्वयमेव तत्र कुशाग्राः अध्येतारः, ब्रिलियण्ट् स्टूडेण्ट्स् स्वयमेव साधयिष्यन्ति। अतः मया किमर्थं तावत् मध्ये उक्त्वा ग्रन्थस्य गौरवं करणीयम् इति कृत्वा सर्वाणि उदाहरणानि नोक्तवान् अस्ति। अस्तु, अग्रे शब्दः अस्ति आदिशब्दः। तर्हि आदिं करोति इति आदिकरः। आदिः नाम प्रथमः इति अर्थः। बहुकरः तत्र कथयति पश्यतु, बहु करोति। तर्हि ब्रिलियण्ट् स्टूडेण्ट् किं बहुकरः इति साधयितुं न शक्नुवन्ति स्म वा? शक्नुवन्ति, अवश्यं शक्नुवन्ति, परन्तु तस्य इच्छा। मध्ये मध्ये कानिचन उदाहरणानि दत्तवान्। अध्येतारः पश्येयुः मया कानि उदाहरणानि दत्तानि, कानि न दत्तानि, सर्वाणि साधयेयुः, यानि न दत्तानि तानि अपि साधयेयुः। मध्ये मध्ये किञ्चित् स्मारयामि। न न, परन्तु बहुशब्दविषये अत्र अस्ति कश्चन विशेषः, तद् अग्रे कथयन् अस्ति तं विशेषम्। अत एव बहुकरः इति रूपम् अत्र दत्तवान् अस्ति। तं विषयं वयम् अत्र द्रक्ष्यामः, तं विशेषमपि द्रक्ष्यामः। परन्तु ततः पूर्वं बहु करोति, बहुं करोति इत्यपि शक्यते, बहु करोति इत्यपि शक्यते। बहु इति नपुंसकलिङ्गे यदि इष्टं तर्हि द्वितीयाविभक्ते एकवचने बहु इति भविष्यति मधुशब्दवत्। पुल्लिङ्गे यदि अभीष्टं तर्हि बहुम् एवं गुरुम् इतिवत् द्वितीयविभक्तेः एकवचने भविष्यति। बहु करोति इति बहुकरः। हा, वदतु महोदय, कः प्रश्नः? महोदय, तत्र स्त्रीलिङ्गे न भवति वा, बहुः इति न भवति वा? आम्, स्त्रीलिङ्गे पश्यन्तु, एतत् पश्यन्तु अत्र ब- बहुः एतदस्ति पुल्लिङ्गे एवं रीत्या। बहु केवलम् एतदस्ति नपुंसकलिङ्गे। स्त्रीलिङ्गे द्विधा भवति। बहुः इति स्त्रीलिङ्गे अपि भवति, धेनुशब्दवत् रूपाणि भविष्यन्ति, धेनुः। अपि च तत्र एकं सूत्रमस्ति, बह्वादिभ्यश्च स्त्रीप्रत्ययप्रकरणं, तेन विकल्पेन ङि भवति। अतः बह्वी एवं रीत्या स्त्रीलिङ्गे एतदपि रूपं भवति। नदीशब्दवत् रूपाणि भवन्ति, बह्वी बह्व्यौ बह्व्यः, धेनुः धेनुः धेनवः बहु बहु बहवः। अतः एवम् अत्र अवगतम्। स्पष्टम्? अपि अन्यः प्रश्नः अपि अस्ति। एते शब्दाः यदि एकस्मिन् गणे स्थापयित्वा तस्मात् अनन्तरं टप् प्रत्ययः भवति इति वक्तुं शक्यते। सूत्रं किमर्थम्? यदि एकस्मिन् गणे स्थापयित्वा सः वदति सम्यक् भवति किल? गणे निर्माणस्य तथा विशिष्टं प्रयोजनं नास्ति अत्र। नाम गणे तु बहूनि प्रयोजनानि अन्यानि अपि भवन्ति। यथा उदाहरणाय सर्वादिगणः अस्ति। अस्तु। सर्वादिगणे 35 शब्दाः ये पठिताः सन्ति, तेषां बहूनि प्रयोजनानि सन्ति। कस्कादिगणे पठितानां शब्दानामपि बहूनि प्रयोजनानि सन्ति। अत्रापि गणं कर्तुं शक्नोति, अत्र वक्तुं शक्नोति सः दिवादिभ्यष्टः, सत्यं सत्यम्। एवम् उक्त्वा तथा यदि कथयति तर्हि तेन ते दिवादयः गणपाठे पठनीयाः भविष्यन्ति। गौरवं तु समानम्। यदि कोऽपि वदति दिवादिभ्यष्टः इति उक्त्वा सूत्रं लघु भवति, लाघवं भवति, तर्हि ते दिवादयः के? एतदर्थं तेन गणे एते दिवादयः पठनीयाः भविष्यन्ति खलु। तत्तु यत् लघु भवति किल, तस्मात् ते किं शब्दः। किं किं लघु भवति? यदि तत्र सूत्रे दिवादिभ्यः इति न इति वदति, हा, तत्र तत्र हा, तु गणे ये शब्दाः सन्ति, हा। तेषां तु विवरणं पृथक्तया कर्तुं शक्नुमः। सूत्रं तु लघु भवति किल? सूत्रं लघु भवति, परन्तु पाणिनेः व्याकरणं केवलम् अष्टाध्यायी इत्येव नास्ति खलु। आम् आम्, सत्यं। पाणिनेः व्याकरणं तु पाणिनि पञ्चाङ्गं प्रसिद्धमस्ति। तत् कानि पञ्च अङ्गानि? निरुक्तं न,
नास्ति वा? निरुक् निरुक्तं तु वेदाङ्गम्। वेदाङ्गमस्ति, क्षम्यताम्। हा। एतत्तु धातुपाठः आ, शिक्षाशास्त्र। धातुसूत्रगणोणादि न औणादि न। धातुपाठः, सूत्रपाठः, गणपाठः, गणपाठ, पाणिनीयशिक्षा, लिङ्गानुशासनम्। लिङ्गानुशासनं, सत्यम्। हा। तर्हि एतानि पञ्च अङ्गानि आहत्य पाणिनीयव्याकरणम् इति उच्यते। केवलं पाणिनेः एव वचनं, यद्यपि तत्र भाष्यमपि अस्ति, वार्तिकानि सन्ति, भाष्यमपि अस्ति। भाष्यवार्तिकं मेलयित्वा पाणिनीयं व्याकरणं भवति। तर्हि अहं किमर्थम् एतद् पृच्छन्नस्मि अथवा वदन्नस्मि, अष्टाध्यायी एव केवलं व्याकरणम् अस्ति पाणिनेः इति न, तत्र चत्वारः ग्रन्थाः इतोपि सन्ति। तान् चतुरः ग्रन्थान् आदाय तत्र निर्णयः क्रियते यत् एतत् समग्रं न पाणिनेः व्याकरणं कियदस्ति इति। अतः यदि अत्र दिवादिभ्यष्टः इति कृतं तर्हि गणपाठे ते शब्दाः पठनीयाः भविष्यन्ति। विषयस्तु समानः, न गौरवं तावदेव भविष्यति यावद् भवति। अतः गणपाठे किमर्थं, तदपेक्षया अत्रैव पठामः, अत्रैव पठितवान्। आम्, तर्हि अत्र सूत्रं लघु कृत्वा गणपाठे ते शब्दाः पठनीयाः इति किमर्थं न पाणिनिः कृतवान् इति अन्ततः तु तर्हि एतदेव वक्तव्यम्। स्वतन्त्रस्य मुनेः नियन्तुमशक्यत्वात् सः स्वस्य ग्रन्थस्य रचनायां, स्वस्य ग्रन्थानां रचनासु सः स्वतन्त्रः इत्येव अत्र अन्ततः भवति सिद्धान्तः। अस्तु महोदय, अस्तु। आम्। बहुशब्दविषये कश्चन विशेषः विवक्षितः अस्ति। किं कथयति? बहुशब्दस्य वैपुल्यार्थं संख्यापेक्षया पृथग्ग्रहणम् इति। इदानीमत्र पूर्वपक्षः श्रोतव्यः। सूत्रे अत्र पश्यन्तु, संख्याग्रहणं कृतमस्ति खलु, दृश्यते खलु। हरि ओम्। दृश्यते महोदय। हा। तर्हि बहु इति ग्रहणं न करणीयं, यतः बहु इति संख्या एव अस्ति। कथं? सूत्रकारेण। बहुगण, आम्, बहुगणवतुडति आ, किमपि सङ्ख्यमपि अस्ति। बहुगणवतुडति संख्या। सङ्ख्या। बहुशब्दः, गणशब्दः, वतु प्रत्ययान्तः, डति प्रत्ययान्ताः च ये सन्ति शब्दाः, तेषां तेषां शब्दानां संख्या इत्येव नाम भवति। तेऽपि संख्या कोटौ एव अन्तर्भूताः भवन्ति इति पाणिनिना स्वयमेव पूर्वमुक्तमस्ति खलु। अतः संख्यावाचकस्य बहुशब्दस्य संख्याग्रहणेनैव ग्रहणात्, नाम संख्याग्रहणेनैव बहुशब्दः अपि अन्तर्भवति, अतः पृथक् बहुग्रहणं किमर्थम्? व्यर्थं खलु, न करणीयं खलु इति अत्र जिज्ञासा अथवा प्रश्नः अथवा पूर्वपक्षः। तर्हि अस्य पूर्वपक्षस्य उत्तरं दीयते। भोः, सत्यं, बहुशब्दः संख्या एव भवति, परन्तु तत्र तथापि सूत्रकारः बहुशब्दम् अत्र पठितवान्। किं सूत्रकारः न जानाति वा? सूत्रकारः स्वयमेव बहुशब्दः, बहुशब्दस्य कृते संख्या इति नाम दत्तवान् अस्ति पूर्वम्। अतः संख्याग्रहणेन बहुशब्दः अत्र भवति इति संख्याग्रहणेनैव बहुशब्दस्यापि ग्रहणं भविष्यति। अतः बहुशब्दस्य अत्र पठनस्य अपेक्षैव नास्ति इति किं सूत्रकारः न जानाति वा? इति चेत् जानाति। तथापि बहुग्रहणम् अत्र किमर्थं कृतवान्? विचिन्त्य एव कृतवान्। बहुग्रहणं कृत्वा सः अत्र ज्ञापयितुम् इच्छति यत् बहुशब्दः अत्र वैपुल्यार्थे प्रयुक्तः अस्ति। सम्यक्। बहुशब्दस्य अर्थद्वयं भवति। संख्यादृष्ट्या एकः अर्थः भवति, विपुलता इति दृष्ट्या एकः अर्थः भवति। यथा मम शरीरे
बहु रक्तम् अस्ति इति वदामः तर्हि तत्र कः अभिप्रायः मम शरीरे रक्तस्य विपुलता विपुलता नाम अधिकता वैपुल्यं नाम आधिक्यं हा? तर्हि तत्र मम शरीरे बहु रक्तम् अस्ति इति यदा वदामः तदा तत्र संख्याविवक्षा न भवति खलु आधिक्यविवक्षा भवति आम् यद्यपि कश्चन सैण्टिस्ट् वदेत् भोः रक्तं नाम भवता रक्तेन नाम किं तत्र गृहीतम् रक्त रक्तस्यापि गणनां कर्तुं शक्नुमः रक्तेपि जलांशः अस्ति जले जलस्यापि अणवः भवन्ति ब्लड् इत्यस्यापि अणवः भवन्ति अतः तेपि गणयितुं शक्यन्ते खलु अतः संख्या तत्रापि आगन्तुं शक्नोति खलु इति चेत् सत्यं परन्तु तादृशः व्यवहारः नास्ति खलु एक बूंद के एक बूंद खून में कति कोटि अणवः स्युः कः वा गणनां करोति अतः तथा नास्ति अत्र बहुशब्दः संख्यावाचकः नास्ति अपि तु विपुलार्थः एव अस्ति वैपुल्यार्थे एव प्रयुक्तः वर्तते एतदर्थमेव पृथक्तया अत्र बहुशब्दस्य ग्रहणं कृतं वर्तते तद् अतएव कथयति दीक्षितमहोदयः बहुशब्दस्य वैपुल्यार्थं संख्यापेक्षया पृथक् ग्रहणम् एवं खलु नाम संख्यावाचकः बहुशब्दः अत्र नास्ति इति कारणतः एव संख्यातः भिन्नं ग्रहणं बहुशब्दस्य अत्र कृतं वर्तते इति विशेष अतः दिवविभः इत्यत्र सूत्रप्रसङ्गे संख्यावाचकः बहुशब्दः न स्वीक्रियते नाम संख्या संख्याविवक्षां पुरस्कृत्य बहुकरोति इति बहुकरः इति प्रयोगः असाधु परन्तु बहुशब्दस्य विपुलार्थं पुरस्कृत्यैव बहुकरोति इति बहुकरः इति प्रयोगः एव अत्र साधुः अथ तस्य तादृश अर्थे एव एष प्रयोगः करणीयः इति अस्ति विषयः अवगम्यते आं महोदय अवगम्यते। अस्तु अवगम्यते चेत् सम्यक् तर्हि वयम् अद्य बहुशब्दं यावदेव इदानीं वयं बहु न पठामः अद्य एव अस्तु पर्याप्तम् अस्तु। इतः अग्रे बहु बहु अग्रिमे पाठे पठिष्यामः अस्तु अद्यतनपाठमादाय कोऽपि प्रश्नः तर्हि सः प्रष्टव्यः अन्यथा वयं मङ्गलाचरणं कुर्मः लिपिलिपि इत्यतः अग्रिमे पाठे पठिष्यामि महोदय तत्र मूले तत्र व्याख्याने अधोभागे अस्ति किल आम् एषु इति वा किम् अस्ति तत्र द्वन्द्व सत्यम् ओहो अत्र अस्ति खलु येषां सप्तविंशतेः हा द्वन्द्वान्त द्वन्द्वात् सप्तमी नाम मया उक्तं खलु सर्वोऽपि हा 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 अस्तु तस् द्वन्द्वात् सप्तमी सप्तमी विभक्ति सत्यं तस्मात् अनन्तरम् एषु इति वा किम् अस्ति तदा उक्तं खलु उपरि पश्यन्तु एषु क्रियष्टयः टः नाम एष्विति नाम एषु ऐसा बोल करके हम्म। आगे पंक्ति का आरंभ कर रहे हैं ऐसा कह रहे हैं व्याख्याता ओ एवम् अस्तु। यद्यपि ये मूल में नहीं है इति मूले नास्ति तथापि एषु इति उक्त्वा तत्र सूत्रार्थम् उक्त एतद् व्याख्यातॄणाम् एषा रीतिः शैली भवति शैली अत्र अस्ति। एष्व इति तदा तदा तत्वादिष्वपि इति अहेत्वादिष्विति दिवाकर इति विभाकर इति निशाकर इति मतलब एवं ओ ऐसा इस एवम् प्रकार से क्या कह रहे हैं वो सुनो हाँ? तर्हि एषु एतस्य अर्थं कथयति उपपदेषु इत्यर्थः स च अर्थः अस्माभिः कृतः एव सत्यम्। ज्ञायते स्पष्टम् आम् तर्हि अद्यतनपाठः पर्याप्तः वा इतोपि पठनीयम् अग्रे मम क्लेशः नास्ति पर्याप्तमस्ति महोदय। अस्तु अस्तु अस्तु। तर्हि एतावत् विचिन्त्य आगच्छन्तु अग्रिमकक्षायाम् इतोपि अग्रे पठिष्यामः तर्हि आम् तर्हि भूषणसारकक्षाविषये महोदया वदति स्म काचित् का अस्ति सुधा महोदया वा का अस्तु अहं महोदय आम् सुब्बलक्ष्मी। सुब्बलक्ष्मीजी अस्तु अस्तु तर्हि भवती सन्देशं प्रेषयतु आं अहं महोदय। तर्हि तत्र योजयिष्यामि आम् तदनुसारं पश्यामः आम् मङ्गलाचरणम् वदतु। ॐ
विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः पाणिनिकात्यायनपतञ्जलिभ्यः शक्तिविद्यासम्प्रदायकर्तृभ्यो नमृषिभ्यो मुनिभ्यो बुद्भ्यश्च नमो नमः नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवं च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृतन्तप्रकरणस्य अस्य एकत्रिंशः खलु न द्वात्रिंशः एषः पाठः सम्पन्नतां गतः अग्रिमे पाठे अग्रिमं विषयमादाय उपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः